ദശകം 97 ഉത്തമ ഭക്തി പ്രാർത്ഥനയും മാർക്കണ്ഡേയ കഥയും. ത്രൈഗുണ്യാത് ഭിന്നരൂപം ഭവതി he ഭുവനേ ഹീനമധ്യോത്തമം യജ്ഞാനം ശ്രദ്ധാ ച കർത്താ വസതിരപി സുഖം കർമ്മ ചാഹാരഭേദാഃ त्वक्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनदो मङ्क्षुसिद्धो भवेयम्। त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान्। दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमानस्पर्धासूयादिदोष सददमखिलभूतेषु सम्पूजये त्वाम्। त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिम् कुर्वन्नैकात्म्यबोधे चडिति विकसति त्वन्मयोऽहं चरेयम्। त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशस्तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम्। तं चैनं भक्तियोगं द्रढयितुमयि मे साध्यमारोग्यमायुर्दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजा एव दुग्धम्। मार्कण्डेयो हि पूर्वं गणगनिगदितद्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव फडनिवहैर्द्रावयामास मृत्युम्। मार्कण्डेयश्चिरायुः खलु पुनरपि त्वत्पर पुष्पभद्रा तीरे निन्ने तपस्यन्यतुलसुखरदिषट्तुमन्वन्तराणि। देवेन्द्रः सप्तमस्तं सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैर्न तु पुनरशगत्वजनं निर्जयेत् कः। प्रीत्या नारायणाख्यस्त्वमथ नरसख प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमानसतु विविधवरैर्लोहितो नानुमेने। द्रष्टुं मायां त्वदीयां किल पुनरवृणोद्भक्तितृप्तान्तरात्मा माया दुःखानभिज्ञस्तदपि मृगयते नूनमाश्चर्यहेतोः। यादे त्वय्याशुवादाकुलजलदगलतोयपूर्णादिघूर्ण सप्तार्णो राशिमग्ने जगदि सतु जले सम्भ्रमन् वर्षकोटीः। दीनप्रैक्षिष्टदूरे वडदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकम्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्दं वडस्य पत्रस्य पुडेशयानं बालं मुकुन्दं मनसा स्मरामि। दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतस्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्ट पुनरिह सकलं दृष्टवान् विष्टपौखम्। भूयोऽपि श्वासवादैर्बहिरनुपतितो वीक्षितस्त्वत् कटाक्षैर्मोदादाश्लेष्टुकामस्त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत्। गौर्या सार्धं तदग्रे पुरपिदथ। गतस्त्वत्प्रियप्रेक्षणार्थी सिथानेवास्य दत्त्वा स्वयमयमजरा मृत्युतादीन् गतोऽभूत्। एवं त्वत्सेवयैव स्मररिपुरभि सम्प्रीयते येन तस्मान् मूर्तित्रयात्मकस्त्वं ननु सकलनियन्देदि सुव्यक्तमासीद। सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द। हर नमः पार्वतीपदये हर हर महादेव। त्र्यंशेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराण्यूर्ध्वमूर्ध्वं तेभ्योऽप्यूर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः। तत्र त्वं कारणाम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपदे पाहि मां सर्वरोगात्। सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द।